श्रीमद्वाल्मीकि रामायणं बालकाण्डम् एकविंशः सर्गः। तच्छ्रुत्वा वचनं तस्य स्नेहपर्याकुल अक्षरं समन्युः कौशिकः वाक्यं प्रत्युवाच महीपतिं पूर्वम् अर्थं प्रतिश्रुत्य प्रतिज्ञां हातुमिच्छसि राघवाणाम् अयुक्तो अयं कुलस्य अस्य विपर्ययः यदि इदं ते क्षमं राजन् गमिष्यामि यथागतं मिथ्या प्रतिज्ञः काकुत्स्थः सुखी भव सुहृद्व्रतः तस्य रोषपरीतस्य विश्वामित्रस्य धीमतः चचाल वसुधा कृष्णा देवानां च भयं महत् त्रस्तरूपं तु विज्ञाय जगत्सर्वं महान् ऋषिः नृपतिं सुव्रतः धीरः वसिष्ठः वाक्यमब्रवीत् इक्ष्वाकूणां कुले जातः साक्षात् धर्मैव अपरः धृतिमान् सुव्रतः श्रीमान् न धर्मं हातुम् अर्हसि त्रिषु लोकेषु विख्यातः धर्मात्मा इति राघवः स्वधर्मं प्रतिपद्यस्व न अधर्मं वोढुम् अर्हसि प्रतिश्रुत्य करिष्ये इति उक्तं वाक्यम् अकुर्वतः इष्टापूर्तवदः भूयात् तस्मात् रामं विसर्जय अकृत अस्त्रं वा न एनं शक्ष्यन्ति राक्षसाः गुप्तं कुशिकपुत्रेण ज्वलनेन अमृतं यथा एष विग्रहवान् धर्मः एष वीर्यवतां वरः एष विद्याधिकः लोके तपसश्च परायणम् एषः अस्त्रान् विविधान् वेति त्रैलोके स चराचरे न एनम् अन्यः पुमान् वेति न च वेत्स्यन्ति केचन न देवा न ऋषयः केचित् न अमराः न च राक्षसाः गन्धर्वयच्छ प्रवराः स किन्नर महाउरगाः सर्व अस्त्राणि कृशाश्वस्य पुत्राः परमधार्मिकाः कौशिकाय पुरा दत्ता यदा राज्यं प्रशासति ते अपि पुत्राः कृशाश्वस्य प्रजापति सुताः न एकरूपा महावीर्याः दीप्तिमन्तः जयावहाः जया च सुप्रभा चैव दक्षकन्येषु मध्यमे ते सूते अस्त्राणि शस्त्राणि 100 परमभास्वरं 50 सुतान् लेभे जया लब्धवरान् वदाय असुरसैन्यानाम् अप्रमेयान् अरूपिणः सुप्रभा अजनयच्चापि पुत्रान् 50 पुनः संहारान् नाम दुर्दर्शान् आक्रामान् बलीयसः तानि च अस्त्राणि वेति एष यथावत् कुशिकात्मजः अपूर्वाणां च जनने शक्तः भूयश्च धर्मवित् तेन अस्य मुनिमुख्यस्य धर्मज्ञस्य महात्मनः न किञ्चित् अस्ति अविदितं भूतं भव्यं च राघवः एवं वीर्यः महातेजाः विश्वामित्रः महायशाः न रामगमने राजन् संशयं गन्तुम् अर्हसि तेषां निग्रहणे शक्तः स्वयं च कुशिकात्मजः तव पुत्रहितार्थाय त्वाम् उपेत्य अभियाचते इति मुनिवचनान् प्रसन्नचित्तः रघुवृषभश्च मुमोद पार्थिव अग्रयः गमनम् अभिरुरोच राघवस्य प्रथितयशाः कुशिकात्मजाय बुद्ध्या इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे एकविंशः सर्गः। सीतारामाभ्यां नमः। द्वाविंशः सर्गः। तथा वसिष्ठे ब्रुवति राजा दशरथः स्वयं प्रहष्टवदनः रामम् आजुहाव स लक्ष्मणं कृतस्वस्ति अयनं मात्रा पित्रा दशरथेन च पुरोदसा वसिष्ठेन मङ्गलैः अभिमन्त्रितं स पुत्रं मूर्धनि उपाग्राय राजा दशरथः तदा ददौ कुशिकपुत्राय सुप्रीतेन अन्तरात्मना ततो वायुः सुखस्पर्शः नीरजस्कः ववौ तदा विश्वामित्रगतं रामं दृष्ट्वा राजीवलोचनं पुष्पवृष्टिः महती आसीत् देवदुन्दुभिनिस्वनैः शङ्खदुन्दुभिनिर्घोषः प्रयाते तु महात्मनि विश्वामित्रः ययौ अग्रे ततो रामो महायशाः काकपच्छधरः धन्वीं तं च सौमित्रिः अन्वगात् कलापिनौ धनुष्पाणि शोभयानौ दिशो दश विश्वामित्रं महात्मानं त्रिशीर्षाविव पन्नगौ अनुजग्मतुः अक्षुद्रौ पितामहम् इव अश्विनौ अनुयातौ श्रिया दीप्तौ शोभयन्तौ अनिन्दितौ तथा कुशिकपुत्रं तु धनुष्पाणिषु अलङ्कृतौ बद्ध गोदाङ्गुलित्राणौ
खड्गवन्तौ महाद्युति कुमारौ चारुवपुषौ भ्रातरौ रामलक्ष्मणौ अनुयातौ श्रिया दीप्तौ शोभयेता एताम् अनिन्दितौ स्थाणुं देवम् इव अचिन्त्यं कुमारौ इव पावकी अद्यर्धयोजनं गत्वा सरैवा दक्षिणे तटे रामेति मधुरां वाणीं विश्वामित्रः अभ्यभाषत गृहाणवत्स सलिलं मा भूतकालस्य पर्ययः मन्त्रग्रामं गृहाणत्वं बलाम् अतिबलां तथा न श्रमः न ज्वरः वाते न रूपस्य विपर्ययः न च सुप्तं प्रमत्तं वा दर्शयन्ति नैऋताः न बाह्वोः सदृशो वीर्ये पृथिव्याम् अस्ति कश्चन त्रिषु लोकेषु वा राम न भवेत् सदृशः तव बलामतिबलां चैव पठतः तात राघव न सौभाग्ये न दाक्षिण्ये न ज्ञाने बुद्धिनिश्चये न उत्तरे प्रतिवक्तव्ये समो लोके तव अनग एतद्विद्याद्वये लब्धे न भवेत् सदृशः तव बला च अतिबला चैव सर्वज्ञानस्य मातरौ क्षुत्पिपासेन ते राम भविष्येते नरोत्तम बलामतिबलां चैव पठतः तात राघव गृहाण सर्वलोकस्य गुप्तये रघुनन्दन विद्याद्वयं मदीयाने यशश्च अत भवेत् भुवि पितामह सुते हि एते विद्ये तेजस्समन्विते प्रदातुं तव काकुस्थ सदृशः त्वं हि पार्थिव कामं बहुगुणाः सर्वे त्वयि एते न अत्र संशयः तपसा संवृते च एते बहुरूपे भविष्यतः ततो रामः जलं स्पृष्ट्वा प्रकृष्टवदनः शुचिः प्रतिजग्राह ते विद्ये महर्षेः भावितात्मनः विद्या समुदितः रामः शुशुभे भीमविक्रमः सहस्ररश्मिः भगवान् शरदीव दिवाकरः गुरुकार्याणि सर्वाणि नियुज्य कुशिकात्मजे ऊषुः तां जननीं तत्र सरैवां ससुखं त्रयः दशरथ नृपसूनु सत्तमाभ्यां तृणशयने अनुचिते तदा उचिताभ्यां कुशिकसुतवचः अनुलालिताभ्यां सुखमिव सा बिबभौ विवावरी च इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे द्वाविंशः सर्गः सीतारामाभ्यां नमः। 23 सर्गः प्रभातायां तु शर्वर्यां विश्वामित्रः महामुनिः अभ्यभाषत काकुस्थौ शयानौ पर्णसंस्तरे कौसल्या सुप्रजा राम पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकं तस्य ऋषेः परम उदारं वचः श्रुत्वा नरोत्तमौ स्नात्वा कृत उदकौ वीरौ जयपतुः परमं जपं कृत आह्निकौ महावीर्यौ विश्वामित्रं तपोधनम् अभिवाद्य अतिसंहृष्टौ गमनाय अभितस्ततुः तौ प्रयान्तौ महावीर्यं दिव्यां त्रिपदगां नदीं ददृशाते ततस्तत्र सरैवा सङ्गमे शुभे तत्र आश्रमपदं पुण्यं ऋषीणां भावितात्मनां बहुवर्षसहस्राणि तप्यतां परमं तपः तं दृष्ट्वा परमप्रीतौ राघवौ पुण्यम् आश्रमम् ऊचतुः तं महात्मानं विश्वामित्रम् इदं वचः कस्य अयम् आश्रमः पुण्यः को नु अस्मिन् वसते पुमान् भगवन् श्रोतुम् इच्छावः परं कौतूहलं हि नौ तयोः तद्वचनं श्रुत्वा प्रहस्य मुनिपुङ्गवः अब्रवीत् श्रूयतां राम यस्य अयं पूर्व आश्रमः कन्दर्पः मूर्तिमान् आसीत् काम इत्युच्यते बुधैः तपस्यन्तम् इह स्थाणुं नियमेन समाहितं कृत उद्वाहं तु देवेशं गच्छन्तं स मरुद्गणं दर्शयामास दुर्मेधा हुङ्कृतश्च महात्मना अवद्यातश्च रुद्रेण चक्षुषा रघुनन्दन व्यशीर्यन्त शरीरात् स्वात् सर्वगात्राणि दुर्मते तत्र गात्रं हतं तस्य निर्दग्धस्य महात्मनः अशरीरः कृतः कामः क्रोधात् देवेश्वरेणः अनङ्ग इति विख्यातः तदा प्रभृति राघव स च अङ्गविषयः श्रीमान् यत्र अङ्गं स मुमोचः तस्य अयम् आश्रमः पुण्यः तस्य इमे मुनयः पुरा शिष्याः धर्मपरा वीर तेषां पापं न विद्यते इह अद्य रजनीं राम वसेम शुभदर्शने पुण्ययोः सरितो मध्ये
सरितोः मध्ये श्वः तरिष्यामहे वयम् अभिगच्छामहे सर्वे शुचयः पुण्यमाश्रमम् इह वासः परः अस्माकं सुखं वत्स्यामहे निशां स्नाताश्च कृतजप्याश्च हुतहव्याः नरोत्तम तेषां संवदतां तत्र तपो दीर्घेण चक्षुषा विज्ञाय परमप्रीताः मुनयः हर्षमागमन अर्घ्यं पाद्यं तथा आतिथ्यं निवेद्य कुशिकात्मजे रामलक्ष्मणयोः पश्चात् अकुर्वन् अतिथिक्रियां सत्कारं सम् अनुप्राप्य कथाभिः अभिरञ्जयन् यथार्हम् अजपन् सन्ध्यां ऋषयः ते समाहिताः तत्र वासीभिः आनीताः मुनिभिः सुव्रतैः सह न्यवसन् सुखं तत्र कामाश्रमपदे तदा कथाभिः अभिरामौ नृपात्मजौ रमयामास धर्मात्मा कौशिकः मुनिपुङ्गवः इत्यादि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 23 सर्गः। सीतारामाभ्यां नमः। 24 सर्गः। ततः प्रभाते विमले कृत आह्निकम् अरिन्दमौ विश्वामित्रं पुरस्कृत्य नद्यास्तीरम् उपागतौ ते च सर्वे महात्मानः मुनयः संशितव्रताः उपस्थाप्य शुभां नावं विश्वामित्रमत अब्रुवन् आरोहतो भवान् नावं राजपुत्र पुरस्कृतः अरिष्टं गच्छ पन्थानं माभूत् कालस्य पर्ययः विश्वामित्रः तथा इति उक्त्वा तान् ऋषीन् प्रतिपूज्य च तथा सहितः ताभ्यां सरितं सागरं गमां तत्र शुश्राव वैशब्दं तोयसंरम्भ वर्धितं मध्यमागम्य तोयस्य तस्य शब्दस्य निश्चयं ज्ञातु कामः महातेजाः सह रामः कनीयसा अथ रामः सरित्मध्ये पप्रच्छ मुनिपुङ्गवं वारिणो विद्यमानस्य किम् अयं तुमुलो ध्वनिः राघवस्य वच श्रुत्वा कौतूहलसमन्वितं कथयामास धर्मात्मा तस्य शब्दस्य निश्चयं कैलासपर्वते राम मनसा निर्मितं परं ब्रह्मणा नरशार्दूल तेन इदं मानसं सरः तस्मात् शुश्राव सरसः स अयोध्याम् उपगूहते सरप्रवृत्ता सरयोः पुण्या ब्रह्मशरश्च्युता तस्य अयं तुमुलः अतुलः शब्दः जाह्नवीम् अभिवर्तते वारिसंक्षोभजः राम प्रणामं नियतः कुरु ताभ्यां तु तौ उभौ कृत्वा प्रणामम् अतिधार्मिकौ तीरं दक्षिणमासाद्य जग्मतुः लघुविक्रमौ स वनं घोरसङ्काशं दृष्ट्वा नरवरात्मजः प्रकटम् ऐक्ष्वाकः पप्रच्छ मुनिपुङ्गवम् अहो वनमिदं दुर्गं जिल्लिकागणसंयुतं भैरवैः श्वापदैः कीर्णं शकुन्तैः दारुण अरवैः नानाप्रकारैः शकुनैः वाष्यद्भिः भैरवस्वनैः सिंहव्याघ्रवराहैश्च वारणैश्चापि शोभितं दव अश्वकर्णककुभैः बिल्वतिन्दुकपाटलैः सङ्कीर्णबदरीभिश्च किं नु इदं दारुणं वनं तमुवाच महातेजा विश्वामित्रः महामुनिः श्रूयतां वत्सकाकुस्थ यस्य एतद्दारुणं वनम् एतौ जनपदौ स्फीतौ पूर्णम् आस्थां नरोत्तम मलदाश्च करुषाश्च देवनिर्माणनिर्मितौ पुरा वृत्रवदे राममलेन सम् अभिप्लुतं क्षुधा चैव सहस्राक्षं ब्रह्महत्या समाविशत् तम् इन्द्रं मलिनं देवाः ऋषयश्च तपोधनाः कलशैः स्नापयामासुः मलं च अस्य प्रमोचयन् इह भूम्यां मलं दत्त्वा देवाः कारुषमेव च शरीरजं महेन्द्रस्य ततो हर्षं प्रपेदिरे निर्मलः निष्करुषश्च शुद्धः इन्द्रः यथाभवत् ततो देशस्य सुप्रीतः वरं प्रादात् अनुत्तमम् इमौ जनपदौ स्फीतौ ख्यातिं लोके गमिष्यतः मलदाश्च करुषाश्च मम अङ्गमलधारिणौ साधु साधु इति तं देवाः पाकशासनम् अब्रुवन् देशस्य पूजां तां दृष्ट्वा कृतां शक्रेण धीमता एतौ जनपदौ स्फीतौ दीर्घकालम् अरिन्दम मलदाश्च करुषाश्च मुदिता धनधान्यतः कस्यचित्तु अथ कालस्य यक्षिणी कामरूपिणी बलं नागसहस्रस्य धारयन्ती तथा हि अभूत् ताटका नाम भद्रं ते भार्या सुन्दस्य धीमतः मारीचः राक्षसः पुत्रः तस्य यस्याः शक्रपराक्रमः वृत्तबाहुः महाशीर्षः
विपुल आस्य तनुर्महान् राक्षसः भैरव आकारः नित्यं त्रासयते प्रजाः इमो जनपदौ नित्यं विनाशयति राघव मलदांश करुषांश ताटका दुष्टचारिणी सा इयं पन्थानमावृत्य वसति अत्यर्धयोजने अत एव च गन्तव्यं ताटकाया वनं यतः स्वबाहुबलमाश्रित्य जहि इमां दुष्टचारिणीं मन्नियोगात् इदं देशं कुरु निष्कण्टकं पुनः न हि कश्चित् इमं देशं शक्तः हि अगन्तुम् ईदृशं यच्छिन्या घोरया राम उत्सादितम् असह्यया एतत् ते सर्वमाख्यातं यथा एतत् दारुणं वनं यक्ष्या च उत्सादितं सर्वमद्यापि न निवर्तते। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 14 सर्गः। सीतारामाभ्यां नमः। 15 सर्गः। अथ तस्य अप्रमेयस्य मुनेः वचनमुत्तमं श्रुत्वा पुरुषशार्दूलः प्रत्युवाच शुभां गिरम् अल्पवीर्या यदा यक्षी श्रूयते मुनिपुङ्गव कथं नागसहस्रस्य धारयति अबलाबलम् इत्युक्तं वचनं श्रुत्वा राघवस्य अमितओजसः हर्षयन् श्लक्ष्णया वाचा स लक्ष्मणम् अरिन्दमं विश्वामित्रः अब्रवीद्वाक्यं शृणु येन बलोत्कटा वरदानकृतं वीर्यं धारयति अबलाबलम्। पूर्वमासीत् महायक्षः सुकेतुर्नाम वीर्यवान् अनपत्यः शुभाचारः स च तेपे महत्तपः पितामहस्तु सुप्रीतः तस्य यक्षपतेः तदा कन्यारत्नं ददौ राम ताटकां नामतः ददौ नागसहस्रस्य बलं च अस्याः पितामहः दातु एव पुत्रं यक्षाय ददौ च असौ महायशाः तां तु बालां विवर्धन्तीं रूपयौवनशालिनीं जम्बपुत्राय सुन्दाय ददौ भार्यां यशस्विनीं कस्यचित् अथ कालस्य यक्षी पुत्रं व्यजायत मारीचं नाम दुर्दर्शं यः शापात् राक्षसः अभवत् सुन्देतु निगते राम अगस्त्यं ऋषिसत्तमं ताटकासः पुत्रेण प्रदर्शयितुमिच्छति पक्षार्थं जात संरम्भा गर्जन्ती सा अभ्यधावत आपतन्तीं तु तां दृष्ट्वा अगस्त्यः भगवान् ऋषिः राक्षसत्वं भजस्व इति मारीचं व्याजहारसः अगस्त्यः परम अमर्षः ताटकामपि शप्तवान् पुरुषादि महायक्षी विकृतानना इदं रूपं विहाय आशु दारुणं रूपमस्तु ते सा एषा शापकृत अमर्षा ताटका क्रोधमूर्छिता देशम् उत्सादयति येनम् अगस्त्य आचरितं शुभं येनां राघव दुर्वृत्तां यक्षीं परमदारुणां गोब्राह्मणहितार्थाय जहि दुष्टपराक्रमां न हि येनां शापसंसृष्टां कश्चित् उत्सहते पुमान् निहन्तुं त्रिषु लोकेषु त्वामृते रघुनन्दन न हि ते स्त्रीवधकृते घृणाकार्या नरोत्तम चातुर्वर्ण्यहितार्थं हि कर्तव्यं राजसूनुना नृशंसम् अनृशंसं वा प्रजारक्षणकारणात् पातकं वा स दोषं वा कर्तव्यं रक्षता सदा राज्यभारनियुक्तानां एष धर्मसनातनः अधर्म्यां जहि काकुस्थ धर्मो हि अस्यां न विद्यते श्रूयते हि पुरा शक्रः विरोचनसुतां नृप पृथिवीं हन्तुमिच्छन्तीं मन्तराम् अभ्यसूदयत् विष्णुना च पुरा राम भृगुपत्नी पतिव्रता अनिद्रं लोकमिच्छन्ति काव्यमाता निषूदिता एतैश्च अन्यैश्च बहुभिः राजपुत्रैः महात्मभिः अधर्मसहिता नार्यः हता पुरुषसत्तमैः तस्मात् येनां घृणां त्यक्त्वा जहि मत्शासनात् नृप। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 15 सर्गः। सीतारामाभ्यां नमः। 16 सर्गः। मुनेः वचनम् अक्लीबं श्रुत्वा नरवरात्मजः राघवः प्राञ्जलिर्भूत्वा प्रत्युवाच दृढव्रतः पितुः वचन निर्देशात् पितुर्वचन गौरवात् वचनं कौशिकस्य इति कर्तव्यम् अविशङ्कया अनुशिष्टः अस्मि अयोध्यायां गुरुमध्ये महात्मना पित्रा दशरथेन अहं न अवज्ञेयं हि तद्वचः सो अहं पितुर्वचः श्रुत्वा शासनात् ब्रह्मवादिनः करिष्यामि न सन्देहः ताटका वदम् उत्तमं गोब्राह्मणहितार्थाय देशस्य च हिताय च तव चैव अप्रमेयस्य वचनं कर्तुमुद्यतः एवमुक्त्वा धनुर्मध्ये बद्ध्वा मुष्टिम् अरिन्दमः जाघोषम् अकरोत् तीव्रं दिशशब्देन नोदयन् तेन शब्देन वित्रस्ता ताटका वनवासिनः ताटका च सा सुसंक्रुद्धा तेन शब्देन मोहिता तं शब्दम् अभिनिध्याय
राक्षसी क्रोधमूर्छिता श्रुत्वा च अभ्यद्रवत् क्रुद्धा यत्र शब्दो विनिसृतः तां दृष्ट्वा राघवः क्रुद्धां विकृताननां प्रमाणेन अतिवृद्धां च लक्ष्मणं सो अभ्यभाषत पश्य लक्ष्मण यक्षिण्याः भैरवं दारुणं वपुः विद्येरन् दर्शनात् अस्याः बीरूणां हृदयानि च एतां पश्य दुरादर्शां माया बलसमन्वितां विनिवृत्तां करोमि अद्य कर्णाग्रनासिकां न हि येनाम् उत्सहे हन्तुं स्त्रीस्वभावेन रक्षितां वीर्यं च अस्या गतिं चैव हन्यामि इति हि मे मतिः एवं ब्रुमाणे रामे तु ताडका क्रोधमूर्छिता उद्यम्य बाहुं गर्जन्ति राममेव अभ्यधावत विश्वामित्रस्तो ब्रह्मर्षिः हुङ्कारेण अभिवर्ष्यतां स्वस्ति राघवयोः अस्तु जयं चैव अभ्यभाषत उद्दुन्वाना रजोघोरं ताटका राघवौ उभौ रजो मेघेन महता मुहूर्तं सा व्यमोहयत् ततो मायां सम् आस्थाय शिलावर्षेण राघवौ अवाकिरन् सुमहता ततश्चुक्रोध राघवः शिलावर्षं महत्तस्याः शरवर्षेण राघवः प्रतिवार्य उपधावन्त्याः करौ चिच्छेदपत्रिभिः ततच्छिन्नभुजां श्रान्ताम् अभ्यासे परिगर्जति सौमित्रिः अकरोत् क्रोधात् हत कर्ण अग्रनासिकां कामरूपधरासा तु कृत्वा रूपाणि अनेकशः अन्तर्धानं गता यक्षी मोहयन्ति स्वमायया अश्मवर्षं विमुञ्चन्ति भैरवं विचचारसा ततस्तौ अश्मवर्षेण कीर्यमाणौ समन्ततः दृष्ट्वा घातिसुतः श्रीमान् इदं वचनम् अब्रवीत् अलं ते गृणया राम पाप एषा दुष्टचारिणी यज्ञविघ्नकरी यक्षी पुरा वर्धेत मायया वध्यतां तावत् एव एषा पुरा सन्ध्या प्रवर्तते रक्षांसि सन्ध्याकाले तु दुर्दर्शानि भवन्ति इत्युक्तः स तु तां यक्षीम् अश्ववृष्ट्या अभिवर्षिणीं दर्शयन् शब्दवेदित्वं तां रुरोध सायकैः सा रुद्धाबाणजालेन माया बलसमन्विता अभिदुद्राव काकुस्थं लक्ष्मणं च विनेदुषी ताम् आपतन्तीं वेगेन विक्रान्ताम् अशनीम् इव शरेण उरसि विव्याध सा पपात ममार च तां हतां भीमसङ्काशां दृष्ट्वा सुरपतिः तदा साधु साधीति काकुस्थं सुराश्च अपि अभिपूजयन् उवाच परमप्रीतः सहस्राक्षः पुरन्दरः सुराश्च सर्वे संहृष्टाः विश्वामित्रम् अथ अब्रुवन् मुने कौशिक भद्रं ते स इन्द्राः सर्वे मरुद्गणाः तोषिताः कर्मेण अनेन स्नेहं दर्शय राघवे प्रजापतेः कृशाश्वस्य पुत्रान् सत्यपराक्रमान् तपोबलभृतः ब्रह्मन् राघवाय निवेदय प्रात्रभूतश्च ते ब्रह्मन् तव अनुगमने रतः कर्तव्यं सुमहत् कर्म सुराणां राजसूनुनाम् एवमुक्त्वा सुरा सर्वे जग्मुः हृष्टा विहाय सं विश्वामित्रं पूजयन्तः ततः सन्ध्या प्रवर्तते ततो मुनिवरः प्रीतः ताटकावद तोषितः मूर्ध्नि रामम् उपाग्राय इदं वचनमब्रवीत् इह अद्य रजनी राम वसाम शुभदर्शन श्वप्रभाते गमिष्यामः तदा आश्रमपदं मम विश्वामित्रवचः श्रुत्वा हृष्टः दशरथात्मजः उवास रजनीं तत्र ताटकाया वने सुखं मुक्तशापं वनं तच्च तस्मिन्नेव तदा अहनि रमणीयं विबभ्राज यथा चैत्ररथं वनं निगत्यतां यच्च सुतां स रामः प्रशस्यमानः सुरसिद्धसङ्गैः उवास तस्मिन् मुनिना सहैव प्रभातवेलां बोध्यमानः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्यबालकाण्डे 26 सर्गः सीतारामाभ्यां नमः 27 सर्गः अत ताम्रजने उष्य विश्वामित्रः महायशाः प्रहस्य राघवं वाक्यम् उवाच मधुरस्वरं परितुष्टो अस्मि भद्रं ते राजपुत्र महायशः प्रीत्या परमया युक्तः ददामि अस्त्राणि सर्वशः देव असुरगणान् वापि स गन्धर्वपुरगान् भुवि यैः अमित्रान् प्रसख्य आजौ वशीकृत्य जयिष्यसि तानि दिव्यानि भद्रं ते ददामि अस्त्राणि सर्वशः दण्डचक्रं महद्दिव्यं तव दास्यामि राघव धर्मचक्रं ततो वीरकालचक्रं तथैव च विष्णुचक्रं तथा अत्युग्रम् ऐन्द्रं चक्रं तथैव च वज्रम् अस्त्रं नरश्रेष्ठ शैवं शूलवरं तथा अस्त्रं ब्रह्मशिरश्चैव ऐशिकम्
अभिराघव ददामि ते महाबाहो बाह्यम् अस्त्रम् ब्राह्मम् अस्त्रम् अनुत्तमं गदे द्वे चैव काकुस्थ मोदके शिखरी शुभे प्रदीप्ते नरशार्दूल प्रयच्छामि नृपात्मज धर्मपाशम् अहं राम कालपाशं तथैव च वारुणं पाशमस्त्रं च ददामि अहम् अनुत्तमम् अशनी द्वे प्रयच्छामि शुष्क आर्द्रे रघुनन्दन ददामि च अस्त्रं पैनाकम् अस्त्रं नारायणं तथा आग्नेयमस्त्रं दयितं शिखरं नामतः वायव्यं प्रथमं नाम ददामि तव च अनघ अस्त्रं हयशिरः नाम क्रौञ्चमस्त्रं तदेव च शक्तिद्वयं च काकुस्थ ददामि तव राघव कङ्कालं मुसलं घोरं कापालं मत किङ्किणी पदार्थं रक्षसां यानि ददामि एतानि सर्वशः वैद्याधरं महास्त्रं च नन्दनं नामतः असिरत्तं महाबाहो ददामि नृपरात्मज गान्धर्वमस्त्रं दयितं मोहनं नामतः प्रस्वापनं प्रशमनं दद्मि सौम्यं च राघव वर्षणं शोषणं चैव संतापन विलापने मादनं चैव दुर्दर्शं कन्दर्प दयितं तदा गन्धर्वमस्त्रं दयितं मानवं नामतः पैशाचमस्त्रं दयितं मोहनं नामतः प्रतीच नरशार्दूल राजपुत्र महायशः तामसं नरशार्दूल सौमनं च महाबलं संवर्तं चैव दुर्दर्शं मौसलं च नृपात्मज सत्यमस्त्रं महाबाहो तथा मायामयं परं सौरं तेजप्रभं नाम परतेज अपकर्षणं सोम अस्त्रं शिशिरं नाम त्वष्टमस्त्रं सुदारुणं दारुणं च भगस्यापि शीत इषुम् अथ मानवम् एतान् राममहाबाहो कामरूपान् महाबलान् गृहाण परम उदारान् क्षिप्रमेव नृपात्मज तितस्तो प्राङ्मुखः भूत्वा शुचिर्मुनिः वरस्तथा ददौ रामाय सुप्रीतः मन्त्रग्रामम् अनुत्तमं सर्वसङ्ग्रहण येषां दैवतैरपि दुर्लभम् तानि अस्त्राणि तदा विप्रः राघवाय निवेदयत् जपतस्थो मुनेः तस्य विश्वामित्रस्य धीमतः उपतस्थुः महार्गाणि सवर्ण्यस्त्राणि राघवम् ऊचुष्ट मुदिता रामं सर्वे पराञ्जलयस्तदा इमे च परम उदार किङ्कराः तव राघव यद्यत् इच्छसि भद्रं ते तत्सर्वं करवाम वै ततो रामः प्रसन्नात्मा तैः इति उक्तः महाबलैः प्रतिगृह्य च काकुत्स्थः सम् आलभ्य च पाणिना मानसा मे भविष्यद्वम् इति तानि अभ्यचोदयत् ततः प्रीतमना रामः विश्वामित्रं महामुनिम् अभिवाद्य महातेजा गमनाय उपचक्रमे इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 27 सर्गः। श्रीतारामाभ्यां नमः। 28 सर्गः। प्रतिगृह्य ततोऽस्त्राणि प्रकृष्टवदनः शुचिः गच्छन्नेव च काकुत्स्थः विश्वामित्रमथ अब्रवीत् गृहीत अस्त्रः अस्मि भगवन् दुरादर्शः सुरैरपि अस्त्राणां तु अहमिच्छामि संहारान् मुनिपुङ्गव एवं ब्रुवति काकुत्स्थे विश्वामित्रः महातपाः संहारान् व्याजहारत धृतिमान् सुव्रतशुचिः सत्यवन्तं सत्यकीर्तिं दृष्टं रभसम् एव च प्रतिहारतरं नाम पराङ्मुखम् अवाङ्मुखं लक्ष्य अलक्ष्यौ इमौ चैव दृढनाभसुनाभकौ दशाश्च शतवक्त्रौ च दशशीर्ष शत उदरौ पद्मनाभ महानाभौ दुन्दुनाभ स्वनाभकौ ज्योतिषं शकुनं चैव नैरास्य विमलौ उभौ यौगधरं विनिद्रौ च दैत्य प्रमतनौ तथा शुचिबाहुः महाबाहुः निष्कलिः विरुचस्तथा स अर्चिमाली धृतिमाली वृत्तिमान् रुचिः तथा पित्रयः सौमनसश्चैव विदूत मकरौ उभौ परवीरं रथिं चैव धनधान्यौ च राघव कामरूपं कामरुचिं मोहम् आवरणं तथा जृम्बकं सर्पनाथं च पन्थान वरुणौ तथा कृशाश्वतनयान् नाम राम भास्वरान् कामरूपिणः प्रतीच मम भद्रं ते पात्रभूतो असि राघव बाढमित्येव काकुत्स्थः प्रकृष्टेन अन्तरात्मना
दिव्यभास्वरदेहाश्च मूर्तिमन्तः सुखप्रदाः केचित् अंगारसदृशाः केचित् धूम उपमाः तथा चन्द्रार्कसदृशाः केचित् प्रह्व अंजलिपुटाः तथा रामं प्राञ्जलयः भूत्वा अब्रुवन् मधुरभाषिणः इमे स्म नरशार्दूल शादी किं करवाम ते गम्यतामिति तानाः यथा इष्टं रघुनन्दनः मानसाः कार्यकालेषु साहाय्यं मे करिष्यत अथ ते रामम् आमन्त्रय कृत्वा चापि प्रदक्षिणम् एवमस्तु इति काकुत्स्थम् उक्त्वा जग्मुः यथागतं स च तान् राघवः ज्ञात्वा विश्वामित्रं महामुनिं गच्छन् एव अथ मधुरं श्लक्षणं वचनम् अब्रवीत् किम् एतत् मेघसंकाशं पर्वतस्य अभिदूरतः वृक्षखण्डं इतः भाति परं कौतूहलं किमे दर्शनीयं मृगाकीर्णं मनोहरमतीव च नानाप्रकारैः शकुनैः वल्गुभाषैः अलङ्कृतं निःसृता स्मः मुनिश्रेष्ठ कान्ता रात्रौ महर्षणात् अनया तु अवगच्छामि देशस्य सुखवत्तया सर्वं मे शंस भगवान् कस्याश्रमपदं तु इदं सम्प्राप्ता यत्र ते पापाः ब्रह्मज्ञाः दुष्टचारिणः तव यज्ञस्य विघ्नाय दुरात्मानः महात्मने भगवन्तस्य को देशः सात् यत्र तव याज्ञिकी रक्षितव्या क्रिया ब्रह्मन् मया वद्याश्च राक्षसाः एतत् सर्वं मुनिश्रेष्ठ श्रोतुमिच्छामि अहं प्रभो। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 8 सर्गः। सीतारामाभ्यां नमः। 39 सर्गः। अत तस्य अप्रमेयस्य वचनं परिपृच्छतः विश्वामित्रः महातेजा व्याख्यातुम् उपचक्रमे इह राम महाभागो विष्णुः देव नमस्कृतः वर्षाणि सुबहूनि इह तथा युगशतानि च तपश्चरणयोगार्थम् उवास सुमहातपाः एष पूर्वाश्रमः राम वामनस्य महात्मनः सिद्धाश्रम इति ख्यातः सिद्धो हि अत्र महातपाः एतस्मिन्नेव काले तु राजा वैरोचनिः बलिः निर्जित्य दैवतगणान् स इन्द्रान् सह मरुद्गणान् कारयामास तद्राज्यं 3 लोकेषु विश्रुतः यज्ञं चकार सुमहान् असुरेन्द्रः महाबलः बले हेतु यजमानस्य देवाः स अग्निपुरोगमाः समागम्य स्वयं चैव विष्णुम् ऊचुः इह आश्रमे बलिः वैरोचनिः विष्णो यजते यज्ञम् उत्तमम् असमाप्तव्रते तस्मिन् स्वकार्यम् अभिपद्यतां ये च एनम् अभिवर्तन्ते याचितार इतस्ततः यच्च यत्र यतावच्च सर्वं तेभ्यः प्रयच्छति स त्वं सुरहितार्थाय मायायोगम् उपाश्रितः वामनत्वं गतो विष्णो कुरु कल्याणमुत्तमम् एतस्मिन् अन्तरे राम कश्यपः अग्निसमप्रभः आदित्या सहितः राम दीप्यमान इव ओजसा देवी सहायः भगवान् दिव्यं वर्षसहस्रकं व्रतं समाप्य वरदं तुष्टाव मधुसूदनं तपोमयं तपोराशिं तपोमूर्तिं तपात्मकं तपसा त्वां सुतप्तेन पश्यामि पुरुषोत्तमं शरीरे तव पश्यामि जगत् सर्वमिदं प्रभो त्वम् अनादिः अनिर्देश्यः त्वाम् अहं शरणं गतः तमुवाच हरिः प्रीतः कश्यपं गतकल्मषं वरं वरय भद्रं ते वरार्हो असि मत्तः मम तच्छ्रुत्वा वचनं तस्य मारीचः कश्यपः अब्रवीत् आदित्या देवतानां च मम चैव अनुयाचितं वरं वरद सुप्रीतः दातुम् अर्हसि सुव्रत पुत्रत्वं गच्छ भगवन् आदित्या मम च अनग भ्राता भव यवीयां त्वं शक्रस्य असुरसूदन शोकार्थानां तु देवानां साहाय्यं कर्तुमर्हसि अयं सिद्धाश्रमः नाम प्रसादात् ते भविष्यति सिद्धे कर्मणि देवेश उत्तिष्ठ भगवन् इतः अथ विष्णुः महातेजा आदित्यां सम् अजायत वामनं रूपमास्ताय वैरोचिनीम् उपागमत् 3 पदान् अथ भिक्षित्वा प्रतिगृह्य च मेदिनीम् आक्रम्य लोक अर्थी सर्वलोकहितेरतः महेन्द्राय पुनः प्रादात् नियम्य बलिम् ओजसा त्रैलोक्यं स महातेजाः चक्रे शक्रवशं पुनः तेनैव पूर्वम् आक्रान्तः आश्रमः श्रमनाशनः मयापि भक्त्या तस्य एव वामनस्य उपभुज्यते येनम् आश्रमम् आयान्ति राक्षसा विघ्नकारिणः अत्र ते पुरुषव्याघ्र हन्तव्या दुष्टचारिणः अद्य गच्छामहे राम सिद्धाश्रमम् अनुत्तमं तदा आश्रमपदं तात
तवापि एतद्यथा मम इत्युक्त्वा परमप्रीतः गृह्य रामं स लक्ष्मणं प्रविशन् आश्रमपदं व्यरोचत महामुनिः शशीभगतनीहारः पुनर्वसु सम् अन्वितः तं दृष्ट्वा मुनेः सर्वे सिद्धाश्रमनिवासिनः उत्पत्य सहसा विश्वामित्रम् अपूजयन् यदार्हं चक्रिरे पूजां विश्वामित्राय धीमते तथैव राजपुत्राभ्याम् अकुर्वन् अतिथिक्रियां मुहूर्तम् अथ विश्रान्तौ राजपुत्रौ अरिन्दमौ प्राञ्जलिः मुनुशार्दूलम् ऊचतु रघुनन्दनौ अद्य एव दीक्षां प्रविश भद्रं ते मुनिपुङ्गव सिद्धाश्रमो अयं सिद्धः स्यात् सत्यम् अस्तु वचस्तव एवमुक्तः महातेजा विश्वामित्रः महान् ऋषिः प्रविवेश तदा दीक्षां नियत इन्द्रियः कुमारौ अपि तां रात्रिम् उषित्वा सुसमाहितौ प्रभातकाले च उत्थाय पूर्वां सन्ध्याम् उपास्य च प्राशुचि परमं जाप्यं समाप्य नियमेन च हुत अग्निहोत्रम् आसीनं विश्वामित्रम् अवन्दताम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 39 सर्गः। सीतारामाभ्यां नमः। 30 सर्गः। अत तौ देशकालज्ञौ राजपुत्रौ अरिन्दमौ देशे काले च वाज्ञकौ अभूतां कौशिकं वचः भगवन् श्रोतुमिच्छावः यस्मिन् काले निशाचरौ संरक्षिणीयौ तौ ब्रूहि न अतिवर्तेत तत्क्षणम् एवं ब्रुवाणं काकुस्थौ त्वरमाणौ युयुत्सया सर्वे ते मुनयः प्रीताः प्रशंसुः नृपात्मजौ अद्य प्रभृति षड्रात्रं रक्षतां राघवो युवां दीक्षां गतो हि एष मुनिं मौनित्वं च गमिष्यति तौ तु तद्वचनं श्रुत्वा राजपुत्रौ यशस्विनौ अनिद्रं षडहोरात्रं तपोवनम् अरक्षताम् उपासान् चक्रतुः वीरौ यत्तौ परमदन्विनौ ररक्षतुः मुनिवरं विश्वामित्रम् अरिन्दमौ अत काले गते तस्मिन् षष्ठे अहनिकदा तदा गते सौमित्रिम् अब्रवीत रामः यत्तो भव समाहितः रामस्य एवं ब्रुवाणस्य त्वरितस्य युत्सया प्रज्ज्वाल ततो वेदिः स उपाध्याय पुरोहिता स दर्भ चमससृक्खा स समित कुसुमोच्छया विश्वामित्रेण सहिता वेदिः जज्ज्वाल स ऋत्विजा मन्त्रवच्च यथा न्यायं यज्ञो असौ संप्रवर्तते आकाशे च महान् शब्दः प्रादुरासीत् भयानकः आवार्य गगनं मेघः यथा प्रावृषि दृश्यते तथा मायां विकुर्वाणौ राक्षसौ अभ्यधावता मारीचश्च सुबाहुश्च तयोः अनुचराः तथा आगम्य भीमसङ्काशा रुधिरोगान् अवासृजन् तां तेन रुधिरोगेण वेदीं वीक्ष्य समुच्चितां सहसा अभिद्रुतः रामः तान् अपश्यत् ततो दिवि तौ आपतन्तौ सहसा दृष्ट्वा राजीवलोचनः लक्ष्मणं तु अभिसम्प्रेक्ष्य रामः वचनम् अब्रवीत् पश्य लक्ष्मण दुर्वृत्तान् राक्षसान् पिशित अशनान् समादूतान् अनिलेन यथा गणान् करिष्यामि न सन्देहः न उत्सहे गन्तुमीदृशान् इत्युक्त्वा वचनं रामः चापे सन्धाय वेगवान् मानवं परम उदारमस्त्रं परमभास्वरं चिक्षेप परमक्रुद्धः मारीच उरसी राघवः स तेन परमास्त्रेण मानवेन समाहतः सम्पूर्णं योजनशतं क्षिप्तः सागरसम्प्लवे विचेतनं विगूर्णन्तं शीत इषुबलपीडितं निरस्तं दृश्यमारीचं रामः लक्ष्मणमब्रवीत् पश्य लक्ष्मण शीत इषुं मानवं मनुसंहितं मोहयित्वा नयति येनं न च प्राणैः वियुज्यते इमानपि वदिष्यामि निर्घृणान् दुष्टचारिणः राक्षसान् पापकर्मस्तान् यज्ञघ्नान् रुधिर अशनान् इत्युक्त्वा लक्ष्मणं च आशुलाघवं दर्शयन्निव विगृह्य सुमहच्छाप अस्त्रम् आग्नेयं रघुनन्दनः सुबाहु उरसी चिक्षेप स विद्धः प्रापतद्भुवि शेषान् वायव्यमाधाय निजगान महायशाः राघवः परम उदारः मुनीनाम् उदमावहन् स हत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथा इन्द्रः विजये पुरा अत यज्ञे समाप्ते तु विश्वामित्रः महामुनिः निरीतिका दिशो दृष्ट्वा काकुस्थम् इदमब्रवीत् कृतार्थो अस्मि महाबाहो कृतं गुरुवचस्त्वया सिद्धाश्रममिदं सत्यं कृतं वीरमहायशः
स हि रामं प्रशस्य एवं ताभ्यां सन्ध्याम् उपागमत्। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 30 सर्गः। सीतारामाभ्यां नमः।